नमो नमः। सप्तमी कक्षायाः रुचिरा इति पाठपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं तृतीयं पाठं पठामः। पाठस्य नाम अस्ति स्वावलम्बनम्। अस्मिन् भागे वयम् अभ्यासं परिशीलयामः। प्रथमः अभ्यासः उच्चारणं कुरुत। अत्र केचन शब्दाः सन्ति, एतेषाम् उच्चारणं कुर्मः। आदौ अहम् उच्चारामि, तदनु भवान् उच्चारणं करोतु। विं श तिः विंशतिः। द वा विं श तिः द्वाविंशतिः। च तुर् विं श तिः चतुर्विंशतिः। पै च विं श तिः पञ्चविंशतिः। अष् टा विं श तिः अष्टाविंशतिः। न व विं श तिः नवविंशतिः। त रिं शत् त्रिंशत्। द वा त रिं शत् द्वात्रिंशत्। त र यस् त्रिंशत् त्रयस्त्रिंशत्। च तुस् त रिं शत् चतुस्त्रिंशत्। अष् टा त्रिंशत् अष्टात्रिंशत्। न व त्रिंशत् नवत्रिंशत्। चत् वा रिं शत् चत्वारिंशत्। द्वि चत् वा रिं शत् द्विचत्वारिंशत्। त्र यश् चत् वा रिं शत् त्रयश्चत्वारिंशत्। च तुष् चत् वा रिं शत् चतुश्चत्वारिंशत्। सप्त चत् वा रिं शत् सप्तचत्वारिंशत्। पै चा शत् पञ्चाशत्। अधुना अभ्यासस्य द्वितीयं भागं परिशीलयामः। अधोलिखितानां प्रश्नानाम् उत्तराणि लिखत। क भागस्य प्रश्नः अस्ति, कस्य भवने सर्वविध सुखसाधनानि आसन् इति। अस्य प्रश्नस्य उत्तरज्ञानाय पाठं पश्यन्तु। पाठे एवम् अस्ति, श्रीकण्ठस्य पिता समृद्धः आसीत्, अतः तस्य भवने सर्वविधानि सुखसाधनानि आसन्। अतः उत्तरम् अस्ति, श्रीकण्ठस्य भवने सर्वविध सुखसाधनानि आसन् इति। ख भागस्य प्रश्नः अस्ति, कस्य गृहे कोऽपि भृत्यः नास्ति इति। उत्तरज्ञानाय पाठं पश्यामः। पाठे एकत्र श्रीकण्ठः कथयति, मित्र, अहं भवतां सत्कारेण सन्तुष्टोऽस्मि। केवलम् इदमेव मम दुःखं यत् तव गृहे एकोऽपि भृत्यः नास्ति इति।
अनेन पाठांशेन ज्ञायते यत् कृष्णमूर्तेः गृहे कोऽपि भृत्यः नास्ति। अतः उत्तरम् एवं लिखामः। कृष्णमूर्तेः गृहे कोऽपि भृत्यः नास्ति इति। ग भागस्य प्रश्नः अस्ति श्रीकण्ठस्य आतिथ्यं के अकुर्वन् इति। उत्तरज्ञानाय पाठं पश्यामः। पाठे कृष्णमूर्तिः तस्य माता पिता च स्वशक्त्या श्रीकण्ठस्य आतिथ्यम् अकुर्वन् इति अंशः अपि अस्ति। तस्मात् उत्तरम् अभवत् श्रीकण्ठस्य आतिथ्यं कृष्णमूर्तिः तस्य माता पिता च अकुर्वन् इति। घ भागस्य प्रश्नं पश्यन्तु। सर्वदा कुत्र सुखम्? एतस्य उत्तरम् अपि पाठे अस्ति। पश्यन्तु। स्वावलम्बने तु सर्वदा सुखमेव, न कदापि कष्टं भवति इति। अतः उत्तरम् एवं लिखामः। सर्वदा स्वावलम्बने सुखम् इति। ङ भागस्य प्रश्नं पश्यन्तु। श्रीकण्ठः कृष्णमूर्तेः गृहं कदा अगच्छत्? एतस्य उत्तरं पाठे अस्ति। पश्यन्तु। एकदा श्रीकण्ठः तेन सह प्रातः 9 वादने तस्य गृहम् अगच्छत् इति। तस्मात् उत्तरम् अस्ति श्रीकण्ठः एकदा प्रातः 9 वादने कृष्णमूर्तेः गृहम् अगच्छत् इति। च भागस्य प्रश्नं पश्यन्तु। कृष्णमूर्तेः कति कर्मकराः सन्ति? उत्तरज्ञानाय पाठं पश्यामः। तत्र कृष्णमूर्तिः एवं वदति मित्र ममापि 8 कर्मकराः सन्ति। ते च 2 पादौ, 2 हस्तौ, 2 नेत्रे, 2 श्रोत्रे इति। तस्मात् उत्तरं कृष्णमूर्तेः 8 कर्मकराः सन्ति इति भवति। तृतीयः अभ्यासः। चित्राणि गणयित्वा तदग्रे संख्यावाचकशब्दं लिखता। चित्राणि पश्यन्तु। प्रथमकोष्ठके घटाः सन्ति। कति घटाः सन्ति? गणयामः। तदनन्तरं वदामः, लिखामः च। 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 18 घटाः सन्ति। तस्मात् अत्र रिक्तस्थाने 18 इति लिखामः। अपरस्मिन् कोष्ठके कानि सन्ति? सत्यं कन्दुकानि सन्ति। कति कन्दुकानि सन्ति? गणनां कुर्मः। 1 2 3 4 5। प्रथमायां पङ्क्तौ 5 सन्ति। तथैव द्वितीयायां तृतीयायां पङ्क्तौ अपि च 5 5 सन्ति। तेषां योजनं कुर्मः। 5 तथा 5 योजनेन 10 भवति। 10 तथा 5 योजनेन 15 भवति। इत्युक्ते चित्रे 15 कन्दुकानि सन्ति। अतः रिक्तस्थाने 15 इति लिखामः। अन्यकोष्ठके काः सन्ति? तत्र कर्तर्यः सन्ति। कर्तरी इति पदस्य बहुवचनं कर्तर्यः भवति। अत्र अनेकाः सन्ति किल? अतः बहुवचने कर्तर्यः वदामः। कति कर्तर्यः सन्ति? गणयामः। 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20
एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः। चतुर्विंशतिः कर्तर्याः सन्ति। रिक्तस्थाने तथा लिखामः। अपरकोष्ठके आम्रफलानि सन्ति। कति आम्रफलानि सन्ति? गणनां कुर्मः। 1 2 3 4 5 6 7। अस्यां पङ्क्तौ 7 आम्रफलानि सन्ति। द्वितीया पङ्क्तौ अपि 7 आम्रफलानि सन्ति। तृतीया पङ्क्तौ अपि 7 आम्रफलानि सन्ति। तानि आम्रफलानि योजयामः। कति सन्ति? 7 7 च 14। पुनः 7। सम्पूर्णस्य योगः अभवत् 21। अतः रिक्तस्थाने 21 इति लिखामः। अपरस्मिन् कोष्ठके काः सन्ति? सिक्थवर्तिकाः सन्ति। कति सन्ति? गणनां कुर्मः। 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20। एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः 30 एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत्। इत्युक्ते चित्रे 36 सिक्थवर्तिकाः सन्ति। अतः रिक्तस्थाने 36 इति लिखामः। अन्यकोष्ठके कानि सन्ति? अन्यस्मिन् कोष्ठके पत्राणि सन्ति। कति पत्राणि सन्ति इति जानन्ति वा? पत्राणि कति सन्ति इति गणयित्वा वदामः। 1 2 3 4 5 6 7 8 9 10 11। प्रथमायां पङ्क्तौ 11 सन्ति। तथैव द्वितीयायां तथा तृतीयायां पङ्क्तौ अपि 11 सन्ति। तेषां योजनं कुर्मः। 11 तथा 11 योजनेन 22 भवति। 22 तथा 11 योजनेन 33 भवति। इत्युक्ते चित्रे 33 पत्राणि सन्ति। 33 पत्राणि सन्ति। 33 इति रिक्तस्थाने लिखन्तु। चतुर्थः अभ्यासः। मञ्जूषातः अङ्कानां कृते पदानि चिनुत। अत्र मञ्जूषायां 40 27 31 50 28 30 24 इति केचन संख्यावाचकाः शब्दाः सन्ति। तस्य अधः अभ्यासाय ताः एव संख्याः अङ्केषु लिखिताः सन्ति। ज्ञात्वा लिखामः। प्रथमम् अङ्कं पश्यन्तु। अत्र 2 8 इति अङ्कद्वयम् अस्ति। 8 इति अङ्कः 8 इति संख्यां सूचयति। अत्र 2 इति अङ्कः अस्ति किल, सः 20 इति संख्यां सूचयति। अर्थात् 20 तथा 8 इत्यनयोः मेलनेन भवति। अस्यै संख्यायै मञ्जूषायां किं पदम् अस्ति? सत्यम् 28 इति। संख्यायाः अग्रे 28 इति लिखन्तु। एतत् अङ्कं पश्यतु। 27 इति संख्या लिखिता अस्ति। अस्य संस्कृतपदं किम् अस्ति? अत्र 20 अस्ति। अस्य संस्कृतपदम् अस्ति 20। तथा 7
इत्युक्ते सप्त इति योजनेन उच्चारणं 27 भवति। रिक्तस्थाने 27 इति लिखन्तु। अपरम् अंकं पश्यतु। 30 अस्य संस्कृतपदं किम्? अत्र 3 तथा 0 अस्ति। एतस्य उच्चारणं 30 अस्ति। रिक्तस्थाने लिखन्तु। अपरम् अंकं पश्यन्तु। 31 अत्र 1 इति अंकः अस्ति। 3 इति अंकः अपि अस्ति। एषः 30 अंकं सूचयति। 30 तथा 1 इत्ययोः सह उच्चारणं 31 भवति। रिक्तस्थाने लिखन्तु। अपरम् अंकं पश्यन्तु। 24 अस्य संस्कृतपदं किम्? सत्यं 24 इति अस्ति। 24 इत्यत्र 20 तथा 4 इति अंकद्वयम् अस्ति। एतयोः योजनेन 24 भवति। रिक्तस्थाने लिखन्तु। अपरम् अंकं पश्यन्तु। 40 अस्य संस्कृतपदं किम्? 40 अस्ति। 40 इत्यत्र 4 तथा 0 अस्ति। एतयोः संयुक्तम् उच्चारणं 40 अस्ति। 40 इति रिक्तस्थाने लिखन्तु। अपरम् अंकं पश्यन्तु। अस्य संस्कृतपदं किम्? 50 अस्ति। 50 इत्यत्र 5 तथा 0 अस्ति। एतयोः संयुक्त उच्चारणं 50 भवति। रिक्तस्थाने लिखन्तु। पंचमः अभ्यासः। चित्रं दृष्ट्वा मञ्जूषातः पदानि च प्रयुज्य वाक्यानि रचयत। मञ्जूषायां कृषकाः, कृषकौ, एते, एषः, कृषकः इति कर्तृपदानि सन्ति। धान्यं, खननकार्यं, क्षेत्रम् इति कर्मपदानि सन्ति। एते, एषः, एतौ इति सर्वनामपदानि सन्ति। कर्षति, कुरुतः, रोपयन्ति इति क्रियापदानि च सन्ति। कर्तृपदस्य वचनानुसारं क्रियावचनं भवति इति जानन्ति खलु? अतः चित्रं दृष्ट्वा तस्य कर्तुः अनुसारं वाक्यं रचयामः। यथा प्रथमचित्रे एकः कृषकः अस्ति। मञ्जूषायाम् एकवचनपदानि कानि सन्ति इति पश्यामः। धान्यं, एषः, कृषकः, क्षेत्रं, कर्षति, खननकार्यम् इति एतानि एकवचनपदानि सन्ति। वाक्यं रचयामः। एषः कृषकः। एषः कृषकः किं करोति? क्षेत्रं कर्षति। सत्यं, एषः हलेन क्षेत्रं कर्षति। कृषकः इति एकवचनपदम्, एषः इति सर्वनामपदमपि एकवचनपदम्, कर्षति इति क्रियापदमपि एकवचनपदम्, क्षेत्रम् इति तु कर्मपदम्। अपरस्मिन् चित्रे कृषकद्वयम् अस्ति। मञ्जूषायां द्विवचनपदानि कानि सन्ति इति पश्यामः। कृषकौ, एतौ, कुरुतः इति द्विवचनपदानि सन्ति। वाक्यं रचयामः। एतौ कृषकौ। एतौ कृषकौ किं कुरुतः? एतौ कृषकौ खननकार्यं कुरुतः। सत्यम्, एतौ कुदालाभ्यां भूमेः खननकार्यं कुरुतः। अन्यस्मिन् चित्रे अनेके कृषकाः सन्ति। अतः अवशिष्टानि बहुवचनपदानि प्रयुज्य वाक्यं रचयामः। एते कृषकाः। एते कृषकाः किं कुर्वन्ति? एते कृषकाः धान्यं रोपयन्ति। सत्यम्, एते भूमौ धान्यरोपणकार्यं कुर्वन्ति। षष्ठः अभ्यासः। अधोलिखितान् समयवाचकान् अङ्कान्
पदेषु लिखता। संस्कृतभाषायां समयवाचकान् अङ्कान् एवं पठामः, यथा सप्तवादनम्, अष्टवादनम्, त्रिवादनम्, नववादनम्, दशवादनम्, एकवादनम्। अत्र सर्वत्रापि निमेषदर्शिका सूची सर्वस्मात् उपरि 12 स्थिता अस्ति। एकः अपि निमेषः अधिकः नास्ति। यदा अर्धघण्टाकालः अथवा 30 निमेषात्मकः कालः अधिकः भवति तदा अङ्केन सह सार्ध इति योज्यते। यथा सार्धदशवादनम्, सार्धद्विवादनम्, सार्धचतुर्वादनम्, सार्धैकवादनम् इत्यादि। सार्धम् इत्युक्ते अर्धसहितम् इत्यर्थः। एषः नियमः 60 निमेषाः अर्थात् 1 घण्टा, 30 निमेषाः अर्थात् अर्धघण्टा, 15 निमेषाः इत्युक्ते पादघण्टा, 45 निमेषाः अर्थात् पादोनघण्टा। यथा नियमम् अभ्यासं लिखामः। आदौ उदाहरणं पश्यामः। यथा 10.30 इति अङ्काः अत्र लिखिताः सन्ति। अत्र 10 घण्टाः सन्ति। पुनः अर्धघण्टा अपि अस्ति। समयवाचनसन्दर्भे एतेषाम् एवम् उच्चारणं कुर्मः। सार्धदशवादनम् इति। अत्र पुस्तके 12:30 इति लिखितम् अस्ति। एषः दोषपूर्णः अस्ति। अङ्कानुसारम् अस्य शुद्धम् उच्चारणं तु 10:30 एव अस्ति। 10:30 इति पदे शब्दचतुष्टयम् अस्ति। स, अर्ध, दश तथा वादनम् इति। स इत्यस्य अर्थः अस्ति सहितम्। अर्धः अर्थात् हाफ् इति आङ्ग्लभाषायाम्। अर्धसहितं दशवादनम् अर्थात् 10:30। तथैव अन्यान् लिखामः। 500 इति अङ्काः सन्ति। अत्र 5 इति अङ्कः अस्ति। एकः अपि निमेषः अधिकः नास्ति। तस्मात् 5 इति लिखामः। 7.00 इति। अत्र 7 इति अङ्कः अस्ति। अतः 7 इति लिखामः। 3.30 इत्यत्र त्रिवादनात् अर्धघण्टाकालः अधिकः अस्ति। तस्मात् 3:30 इति भवति। 2.30 इत्यत्र द्विवादनात् अर्धघण्टाकालः अधिकः अस्ति। तस्मात् उत्तरं 2:30 इति लिखन्तु। 9.00 इत्यत्र 9 वादनात् अधिकः नास्ति। तस्मात् 9 इति कथ्यते। 1.00 अत्र अपि निमेषाः अधिकाः न सन्ति। अतः अङ्केन सह वादनं योजयामः। 11 इति। 1.2.30 इत्यत्र 12 वादनतः 30 निमेषात्मकः कालः अधिकः अस्ति। तस्मात् उत्तरं 12:30 इति लिखन्तु। 4.30 इत्यत्र 4 वादनात् अर्धघण्टाकालः अधिकः अस्ति। तस्मात् 4:30 इति लिखन्तु। 8.00 अत्र 8 इति संख्या अस्ति। निमेषाः न सन्ति। तस्मात् उत्तरं 8 इति लिखन्तु। 1.30 इत्यत्र
एकवादनात् 30 निमेषात्मकः कालः अधिकः अस्ति। तस्मात् सार्ध एकवादनम् इति लिखन्तु। 7.30 इति। अत्र 7 अर्धघण्टा कालः अधिकः अस्ति। तस्मात् सार्ध 7 इति लिखन्तु। सप्तमः अभ्यासः। मञ्जूषातः पदानि चित्वा रिक्तस्थानानि पूरयता। मञ्जूषायाम् एतानि पदानि सन्ति 6, 30, 31, 2, 12, 28 इति। एतानि पदानि स्वीकृत्य अधः दत्तानि वाक्यानि पूरयामः। प्रश्न संख्या क। ऋतवः भवन्ति। किं भवन्तः जानन्ति कति ऋतवः सन्ति? ऋतवः 6 भवन्ति। अतः 6 इति पदं योजयित्वा वाक्यं लिखामः। 6 ऋतवः भवन्ति। ऋतवः एते सन्ति वसन्तः, ग्रीष्मः, वर्षा, शरद्, हेमन्तः, शिशिरः। प्रश्न संख्या ख। मासाः भवन्ति। मासाः कति भवन्ति? मासाः 12 भवन्ति। लिखन्तु। प्रश्न संख्या ग। एकस्मिन् मासे अथवा दिवसाः भवन्ति। एकस्मिन् मासे 30 अथवा 31 दिवसाः भवन्ति किल? तथैव लिखन्तु। प्रश्न संख्या घ। फरवरी मासे सामान्यतः दिनानि भवन्ति। सामान्यतः कति दिनानि भवन्ति? 28 दिनानि भवन्ति। परन्तु वर्षचतुष्टयेषु एकवारं 29 दिनानि अपि भवन्ति। अतः सामान्यतः इति उच्यते। प्रश्न संख्या ङ। मम शरीरे हस्तौ स्तः। अस्य उत्तरं तु सर्वे जानन्ति किल? सत्यम् उत्तरम्। मम शरीरे 2 हस्तौ स्तः इति। 2 इति पुंलिङ्गपदम् अस्ति। तत् हस्तो इति पुंलिङ्गशब्दस्य विशेषणम् अस्ति। किं भवन्तः जानन्ति भारतीय संवत्सरानुसारं मासानां नामानि कानि? भारतीय वर्षगणनायाः अनुसारं मासाः 12 सन्ति। ते च चैत्रः, वैशाखः, ज्येष्ठः, आषाढः, श्रावणः, भाद्रपदः, आश्विनः, कार्तिकः, मार्गशीर्षः, पौषः, माघः, फाल्गुनः च सन्ति। अत्र प्रतिमासं 30 तिथयः भवन्ति। तिथिः इत्युक्ते दिनम्। ऋतवः के? एकस्मिन् ऋतौ 2 मासौ भवतः। तेषां क्रमः एवं वर्तते। चैत्र-वैशाखयोः ऋतुः वसन्तः अस्ति। ज्येष्ठाषाढयोः ऋतुः ग्रीष्मः अस्ति। श्रावण-भाद्रपदयोः ऋतुः वर्षा अस्ति। आश्विन-कार्तिकयोः ऋतुः शरद अस्ति। मार्गशीर्ष-पौषयोः ऋतुः हेमन्तः अस्ति। माघ-फाल्गुनयोः ऋतुः शिशिरः अस्ति। एतावता तृतीयपाठस्य अभ्यासभागः समाप्तः। अग्रिमभागे पुनर्मिलामः। धन्यवादः।